నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం సుస్వాగతం. ఆదివారం ఉదయాన్నే నిద్రలేచి స్నానాది కార్యక్రమాలు ముగించుకున్న తర్వాత సూర్యభగవానుడికి అర్ఘ్యాన్నిస్తూ ఈ స్తోత్రాన్ని 7 మార్లు పఠించినా విన్నా శత్రుబాధలు అనారోగ్య సమస్యలన్నీ తీరిపోతాయి. కనుక ఈ స్తోత్రాన్ని పఠించి శ్రీ సూర్యనారాయణుని అనుగ్రహానికి పాత్రవుతారని ఈ స్తోత్రాన్ని ఈ వీడియో ద్వారా తెలియజేస్తున్నాం. ధ్యాయే సూర్యమనంతకోటికిరణం తేజోమయం భాస్కరం భక్తానామభయప్రదం దినకరం జ్యోతిర్మయం శంకరం ఆదిత్యం జగదీశమచ్యుతమజం त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमात्यं शुभं कालात्मसर्वभूतात्मा वेदात्मा विश्वतोमुखा जन्ममृत्युर्जराव्याधि संसारभयनाशन ब्रह्मस्वरूपा उदये मध्याह्ने तु महेश्वरा हस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकर एकचक्ररतो यस्य दिव्यकनकभूषिता सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकर पद्महस्ता परं ज्योति परेशाय नमो नमः अण्डयोनिर्महः साक्षी आदित्याय नमो नमः कमलासनदेवेश भानुमूर्ते नमो नमः धर्ममूर्तिर्दयामूर्तिस्तत्त्वमूर्तिर्नमो नमः सकलेशाय सूर्याय शान्तेशाय नमो नमः क्षयापस्मरगुल्मादि दुर्दोषव्याधिनाशनम् सर्वज्वरहरं चैव कुक्षिरोगनिवारणम् एतत्स्तोत्रं शिवं प्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम् इति श्रीसूर्यस्तोत्रं सम्पूर्णम् ध्याये सूर्यमनन्तकोटिकिरणं तेजोमयं भास्करं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमात्यं शुभं कालात्मसर्वभूतात्मा वेदात्मा विश्वतोमुखा जन्ममृत्युर्जराव्याधि संसारभयनाशन ब्रह्मस्वरूपा उदये मध्याह्ने तु महेश्वरा हस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकर एकचक्ररतो यस्य दिव्यकनकभूषिता सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकर पद्महस्ता परं ज्योति परेशाय नमो नमः अण्डयोनिर्महः साक्षी आदित्याय नमो नमः कमलासनदेवेश भानुमूर्ते नमो नमः धर्ममूर्तिर्दयामूर्तिस्तत्त्वमूर्तिर्नमो नमः सकलेशाय सूर्याय शान्तेशाय नमो नमः क्षयापस्मरगुल्मादि दुर्दोषव्याधिनाशनम् सर्वज्वरहरं चैव कुक्षिरोगनिवारणम् एतत्स्तोत्रं शिवं प्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम् इति श्रीसूर्यस्तोत्रं सम्पूर्णम्।
सम्पूर्णम्। ध्याये सूर्यमनन्तकोटिकिरणं तेजोमयं भास्करं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम्। आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमात्यं शुभम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखा जन्ममृत्युर्जराव्याधि संसारभयनाशन ब्रह्मस्वरूपा उदये मध्याह्ने तु महेश्वरा हस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरा एकचक्ररतो यस्य दिव्यकनकभूषिता सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकर पद्महस्ता परं ज्योति परेशाय नमो नमः अन्धयोनिर्महः साक्षी आदित्याय नमो नमः कमलासनदेवेश भानुमूर्ते नमो नमः धर्ममूर्तिर्दयामूर्तिस्तत्त्वमूर्तिर्नमो नमः सकलेशाय सूर्याय शान्तेशाय नमो नमः क्षयापस्मरगुल्मादि दुर्दोषव्याधिनाशनम् सर्वज्वरहरं चैव कुक्षिरोगनिवारणम् एतत्स्तोत्रं शिवं प्रोक्तं सर्वसिद्धिकरं परम् सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम् इति श्रीसूर्यस्तोत्रं सम्पूर्णम्। ध्याये सूर्यमनन्तकोटिकिरणं तेजोमयं भास्करं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम्। आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमात्यं शुभम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखा जन्ममृत्युर्जराव्याधि संसारभयनाशन ब्रह्मस्वरूपा उदये मध्याह्ने तु महेश्वरा हस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरा एकचक्ररतो यस्य दिव्यकनकभूषिता सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकर पद्महस्ता परं ज्योति परेशाय नमो नमः अन्धयोनिर्महः साक्षी आदित्याय नमो नमः कमलासनदेवेश भानुमूर्ते नमो नमः धर्ममूर्तिर्दयामूर्तिस्तत्त्वमूर्तिर्नमो नमः सकलेशाय सूर्याय शान्तेशाय नमो नमः क्षयापस्मरगुल्मादि दुर्दोषव्याधिनाशनम् सर्वज्वरहरं चैव कुक्षिरोगनिवारणम् एतत्स्तोत्रं शिवं प्रोक्तं सर्वसिद्धिकरं परम् सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम् इति श्रीसूर्यस्तोत्रं सम्पूर्णम्। ध्याये सूर्यमनन्तकोटिकिरणं तेजोमयं भास्करं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम्। आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमात्यं शुभम्। कालात्मा सर्वभूतात्मा
वेदात्मा विश्वतोमुखा जन्ममृत्युर्जराव्याधि संसारभयनाशन ब्रह्मस्वरूपा उदये मध्याह्ने तु महेश्वरा हस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकर एकचक्ररतो यस्य दिव्यकनकभूषिता सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकर पद्महस्ता परञ्ज्योति परेशाय नमो नमः अन्धयोनिर्महः साक्षी आदित्याय नमो नमः कमलासनदेवेश भानुमूर्ते नमो नमः धर्ममूर्तिर्दयामूर्तिस्तत्त्वमूर्तिर्नमो नमः सकलेशाय सूर्याय शान्तेशाय नमो नमः क्षयापस्मरगुल्मादि दुर्दोषव्याधिनाशनम् सर्वज्वरहरं चैव कुक्षिरोगनिवारणम् एतत्स्तोत्रं शिवं प्रोक्तं सर्वसिद्धिकरं परम् सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम् इति श्रीसूर्यस्तोत्रं सम्पूर्णम् ध्यायेत् सूर्यमनन्तकोटिकिरणं तेजोमयं भास्करं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमात्यं शुभम् कालात्मसर्वभूतात्मा वेदात्मा विश्वतोमुखा जन्ममृत्युर्जराव्याधि संसारभयनाशन ब्रह्मस्वरूपा उदये मध्याह्ने तु महेश्वरा हस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकर एकचक्ररतो यस्य दिव्यकनकभूषिता सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकर पद्महस्ता परञ्ज्योति परेशाय नमो नमः अन्धयोनिर्महः साक्षी आदित्याय नमो नमः कमलासनदेवेश भानुमूर्ते नमो नमः धर्ममूर्तिर्दयामूर्तिस्तत्त्वमूर्तिर्नमो नमः सकलेशाय सूर्याय शान्तेशाय नमो नमः क्षयापस्मरगुल्मादि दुर्दोषव्याधिनाशनम् सर्वज्वरहरं चैव कुक्षिरोगनिवारणम् एतत्स्तोत्रं शिवं प्रोक्तं सर्वसिद्धिकरं परम् सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम् इति श्रीसूर्यस्तोत्रं सम्पूर्णम् ध्यायेत् सूर्यमनन्तकोटिकिरणं तेजोमयं भास्करं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमात्यं शुभम् कालात्मसर्वभूतात्मा वेदात्मा विश्वतोमुखा जन्ममृत्युर्जराव्याधि संसारभयनाशन ब्रह्मस्वरूपा उदये मध्याह्ने तु महेश्वरा हस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकर एकचक्ररतो यस्य दिव्यकनकभूषिता सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकर
पद्महस्ता परं ज्योति परेशाय नमो नमः। अन्धयोनिर्महः साक्षी आदित्याय नमो नमः। कमलासनदेवेश भानुमूर्ते नमो नमः। धर्ममूर्तिर्दयामूर्तिस्तत्त्वमूर्तिर्नमो नमः। सकलेशाय सूर्याय शान्तेशाय नमो नमः। क्षयापस्मरगुल्मादि दुर्दोषव्याधिनाशनम् सर्वज्वरहरं चैव कुक्षिरोगनिवारणम् एतत्स्तोत्रं शिवं प्रोक्तं सर्वसिद्धिकरं परम् सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम् इति श्रीसूर्यस्तोत्रं सम्पूर्णम्।